त्वा स्वादुनाति भ्रान्तिव्रेणामृताममृतेन मधुमतीं मधुमता सृजामि सग्ं सोमेन सोमोऽस्यश्विभ्यां पचयस्व सरस्वत्यै पचयस्वेन्द्राय सुत्राम्णे पचयस्व परितो खिञ्चता सुतग्ं सोमो ज उत्तमग्ं हविः दधन्वाजो नर्जो अप्सवन्तरा सुखावसो ममद्रिभिः वायोः पूतः पवित्रेण प्रत्याङ्गः सोमो अतिद्रुतः इन्द्रस्य युज्यः सखा वायोः पूतः पवित्रेण प्राङ्गः सोमो अतिद्रुतः इन्द्रस्य युज्यः सखा पुनाति ते परिसृतग्ं सोमग्ं सूर्यस्य दुहिता वारेण शशवता तना ब्रह्मक्षत्रं पवते तेज इन्द्रियग्ं सूरया सोमः सुत आसुतो मदाय शुक्रेण देवदेवताः बिभृद्धिरसेनान्नं जजमानाय देहि कुविदं गजवमन्तो जवञ्चित् यथा दान्त्यनुपूर्वं वियूय इहेहैखां कृणुहि भोजनानि ये बर्हिखो नम उक्तिं जजन्ति उपयामगृहीतोऽस्य श्विभ्यान्त्वा सरस्वत्यै त्वेन्द्राय त्वा सुत्राम्ण एकतेजो निस्तेजसे त्वा वीर्याय त्वा बलाय त्वा नानाहि वां देवहितग्ं सदस्कृतं मासग्ं रक्षाथां परमेभ्यो मन्न सुरात्वमसि सुक्मिणी सोम एकमाहिगुंसीः स्वाञ्जोनिमा विशन्ति उपयामगृहीतोऽस्याश्विनन्ते जः सारस्वतं वीर्यमैन्द्रं बलम् एकतेजो निर्मोदायित्वा नन्दायित्वा महसे त्वा तेजोऽसि तेजो मयि देहि वीर्यमसि वीर्यं मयि देहि बलमसि बलं मयि देह्योजोऽस्योजो मयि देहि मन्युरसि मन्युं मयि देहि सहोऽसि सहो मयि देहि जाव्याघ्रं विखूचिको भौभ्रेकञ्च रक्षति श्येनं पदत्रिणग्ं सिग्गुं हग्गुं सेमं पात्वग्गुं हसः जदापि पेखमातरं पुत्रः प्रमुदितो धयन्न एतत्तदग्ने अनृणो भवाम्यः तौ पितरौ मया सम्प्रेजस्थसम्मा भद्रेण प्रेङ्क्तभिप्रेजस्थभिमा पाप्मना प्रेङ्क्त देवाजज्ञमतन्वत भेखजं भिखजाश्विना वाचा सरस्वती भिखगिन्द्रायेन्द्रियाणि दधतः दीक्षायै रूपग्ं शकपाणिप्रायणी यस्यतोक्मानि त्रयस्य रूपग्ं सोमस्य लाजाः सोमाग्ंशवो मधु आतिथ्यरूपं मासरं महावीरस्य नग्नहुः रूपमुपसदामे तत्तिस्रो रात्रिः सुरासुता सोमस्य रूपं क्रीतस्य परिसृतपरिखिच्यते अश्विभ्यां दुग्धं भेखजमिन्द्रायेन्द्रग्ं सरस्वत्या आसन्दिरूपग्ं राजा सन्ध्यै वेद्यै कुम्भीसुराधानि अन्तर उत्तर वेद्या रूपङ्कारोत्तरोऽभिखक
वेद्या वेदिः समाप्यते बर्हिखा बर्हिरिन्द्रियम् जूपेन जूप आप्यते प्रणीतो अग्निरग्निना हवृद्धानञ्जदशविनाग्निध्रञ्जत्सरस्वती इन्द्रायैन्द्रगुं सदस्कृतं पत्नीशालङ्गारेह पतियः प्रैखेभिः प्रैखानाप्नोत्याप्रीभिराप्रीर्जज्ञस्य प्रयाजेभिरनुयाजान्वखट्कारेभिराहुतिः पशुभिः पशूनाप्नोति पुरोडाशैर्हविर्मुखिया छन्दोभिः सामिधे निर्जाज्याभिर्वखट्कारान्न धानाः करम्भः सक्तवः परिवापः पयोदधि सोमस्य रूपगुंहविख आमिक्षाबाजिनम् मधु दानानाग्गुरूपं कुवलम् परिवापस्य गोधूमाः सक्तूनाग्गुरूपं बदरमुपवाकाः करम्भस्य पयसो रूपं जद्यवादध्नो रूपं कर्कन्धूनि सोमस्य रूपं वाजिनग्गुं सौम्यस्य रूपमामिक्षा आश्रावयेति स्तोत्रियाः प्रत्याश्रावो अनुरूपः जजेति धाज्यारूपं प्रगाथा जेयजामहाः अर्ध अर्चैरुक्थानाग्गुरूपं पदैराप्नोति निविदः प्रणवैः शस्त्राणाग्गुरूपं पयसा सोम आप्यते अश्विभ्यां प्रातः सवनमिन्द्रेणैन्द्रं मध्यन्दिनम् वैश्वदेवग्गुं सरस्वत्या तृतीयमाप्तग्गुं सवनम् वायव्यैर्वायव्यान्याप्नोति स तेन द्रोणकलशम् कुम्भिभ्यामम्भृणौ सुते स्थालीभिस्थालीराप्नोति जदुर्भिराप्यन्ते ग्रहैस्तोमाशविष्टुतिः छन्दोभिरुक्था शस्त्राणि साम्नावभृथ आप्यते इडाभिर्भक्षानाप्नोति सूक्तवाकेनाशिखः शञ्जुना पत्नी सञ्जाजान् समिष्टयजुखा सद्गुस्थाम् व्रतेन दीक्षामाप्नोति दीक्षयाप्नोति दक्षिणाम् दक्षिणा श्रद्धामाप्नोति श्रद्धया सत्यमाप्यते एतावद्रूपं जज्ञस्य जद्देवैर्ब्रह्मणा कृतम् तदेतत्सर्वमाप्नोति जज्ञे सौत्रामणिसुते सुरावन्तं बर्हिखदग्गुं सुवीरं जज्ञग्गुं हिन्वन्ति महिखा नमोभिः दधानाः सोमं दिवि देवता सुमदेमेन्द्रं जजमानाः स्वर्गाः जस्ते रसः संभृत ओखधिखु सोमस्य शुक्मः सूरया सुतस्य तेन जिन्वजमानं मदेन सरस्वतीमश्विना विन्द्रमग्निम् जामश्विना नमुचेरा सुरा दधि सरस्वत्या सुनोदिन्द्रियाय इमन्तग्गुं शुक्रं मधुमन्तमिन्दुग्गुं सोमग्गुं राजानमिह भक्षयामि जदत्र रिक्तग्गुं रसिनः सूतस्य जदिन्द्रो अपि वक्षचिभिः अहं तदस्य मनसा शिवेन सोमग्गुं राजानमिह भक्षयामि
पितृभ्यः सवधायभ्यः सवधा नमः पितामहेभ्यः सवधायभ्यः सवधा नमः प्रपितामहेभ्यः सवधायभ्यः सवधा नमः अक्षन् पितरो मीमदन्त पितरो तीतृपन्त पितरः पितरः शुन्धध्वम् पुनन्तु मा पितरः सोम्यासः पुनन्तु मा पितामहाः पुनन्तु प्रपितामहाः पवित्रेण शतायुखा पुनन्तु मा पितामहाः पुनन्तु प्रपितामहाः पवित्रेण शतायुखा विश्वमायुर्व्यश्नवै अग्न आयुगुंखि पवस आसुवोर्जमिखञ्चनः आरे बाधसवदुच्छुनाम् पुनन्तु मा देवजनाः पुनन्तु मनसा धियः पुनन्तु विश्वा भूतानि जातवेदः पुनीहि मा पवित्रेण पुनीहि मा शुक्रेण देवदिद्यत अग्ने क्रतवा क्रतूरनु जत्ते पवित्रमर्चिख्यग्ने भीततमन्तरा ब्रह्मतेन पुनातु मा पवमानः सो अद्यनः पवित्रेण विचरेखणिः जः पोता स पुनातु मा उभाभ्याम् देव सवितः पवित्रेण सवेन च माम् पुनीः विश्वतः वैष्णवदेवी पुनति देव्या गाद्यस्यामि मा बभ्यस्तन्वो भीतपृष्ठाः तयामदन्तः सधमादे खुब्बयज्ञुष्यामपतयो रयीणाम् जे समानाः समनसः पितरो जमराज्ये ते खान्लोकः स्वधा नमो जज्ञो देवे खुकल्पताम् जे समानाः समनसो जीवा जीवे खुमामकाः ते खाग्गुशरीर्मयि कल्पतामस्मिल्लोके शतगुंसमाः द्वे सृदि अशृणवम् पितॄणामहम् देवानामुतमर्त्यानाम् ताभ्यामिदम् विश्वमेजत्समेति जदन्तरा पितरम् मातरम् च इदग्गुंहविः प्रजननम् मे अस्तु दशवीरग्गुं सर्वगणग्गुसवस्तये आत्मसानि प्रजासानि पशुसानि लोकसान्यभयसानि अग्निः प्रजाम् बहुलाम् मे करोत्तवन्नम् पयोरेतो अस्मासु धत्त उदीरतामवर उत्परास उन्मध्यमाः पितरः सोम्यासः असुञ्ज ईयुरवृका रेतज्ञास्ते नो वन्तु पितरो हवेखु अङ्गिरसो नः पितरो नवगवा अथर्वाणो मृगवः सोम्यासः तेखाम् वयग्गुं सुमतौ जज्ञियानामपि भद्रे सौ मनसे स्याम जेनः पूर्वे पितरः सोम्यासो नूहिरे सोमपीठम् वसिष्ठाः ते विर्जमः सगुंरराणो हविगुह्युषन्नुषद्भिः प्रतिकाममत्तु त्वग्गुं सोमप्रचिकितो मनीखात्वग्गुंरधिष्ठमनुने किपन्थाम् तव प्रणीति पितरो न इन्दो देवे खुरत्नम भजन्त धीराः
त्वया हि नः पितरः सोमपूर्वे कर्माणि चक्रुः पवमानधीराः वन्वन्नवातः परिधीम्रपूर्णुभिरेभिरशवैर्मघवा भवानः त्वग्गुं सोमपितृभिः संविदानो नुद्यावा पृथिवी आततन्थ तस्मै त इन्दो हविखाभिधेमभयग्मुष्यामपतयो रयीणाम् बर्हि खदः पितर ऊत्यर्भागिमावो हव्या चक्रेमाजुखध्वम् त आगता वसाशन्तमेनाथा नः शञ्जोररपो दधात आहं पित्रेन् सुविदत्रां अवित्सिनपातं च विक्रमणं च विष्णोः बर्हि खदो ये सवधया सुतस्य भजन्त पितवस्त इहागमिष्ठाः उपहूताः पितरः सोम्यासो बर्ह्ये खुनिधि खुप्रिये खु त आगमन्तु त इह श्रुवन्त्वधिब्रुवन्तु ते वन्तवस्मान्न आयन्तु नः पितरः सोम्यासोऽग्निख्वात्ताः पथिभिर्देवयानैः अस्मिन् यज्ञे स्वधयामदन्तो धिब्रुवन्तु ते वन्तवस्मान्न अग्निख्वात्ताः पितर एह गच्छत सदः सदत सुप्राणीतयः अत्ताः विगुंखिप्रयतानि बर्ह्यथा रयिगुं सर्ववीरान् दधातन जे अग्निख्वात्ता जे अनग्निख्वात्ता मध्ये दिवाः स्वधयामादयन्ते तेभ्यः स्वराडसुनीतिमेतान् यथा वशन्तन्वं कल्पयाति अग्निख्वात्ता ऋतुमतो हवामहे नाराशगुंसे सोमपीठं ज आशुः तेनो विपरासः सुहवा भवन्तु वयग्मुष्यामपतयो रयीणाम् आच्याजानुदक्षिणतो निगद्ये माञ्जज्ञामभिगृणीत विषवे माहिगुंसिष्टपितरः केनचिन्नो जद्वा आगः पुरुखता कराम आसीनासो अरुणीनामुपस्थे रयिन्धत्तदा सुखे मर्त्याय पुत्रेभ्यः पितरस्तस्य बसवः प्रयच्छत त इहोर्जन् दधात जामग्ने कव्यवाहनतवाञ्चिन्मन्यसे रयिम् तन्नो गीर्भिः शरवाज्यन् देवत्रापनयाजुजम् जो अग्निः कव्यवाहनः पितॄन्यक्षद्रेता वृधः रेदुहव्यानिभोचति देवेभ्यश्च पितृभ्य आ त्वामग्न ईडितः कव्यवाहन वाग्भव्यानि सुरभीणि कृत्वी रादाः पितृभ्यः स्वधयाते अक्षन्नद्धृतवान् देव प्रयताः विगुंखि जे चेह पितरो जे च नेह जांशविद्मजां ऊच न प्रविद्म त्वां वेत्थ जति ते जातवेदः स्वधाभिर्जज्ञगुं सुकृताञ्जुखसव इदं पितृभ्यो नमो अस्त्वद्यजे पूर्वासो ज उपरास ईयुः जे पार्थिवे रजस्यानि खत्ता जेवानूनगुं सुव्रजना सुभ्यक्षु
अधाजथा नः पितरः परासः प्रतनासो अग्न अरेतमा शुखाणाः शुचिदयन्दिधितिमुक्थशासः क्षामा भिन्दन्तो अरुणीरपव्रन्न उषन्तत्वानिधिमज्जुषन्तः समिधिमहि उषन्नुषत आवह पित्रेन्हविखे अत्तवे अपां फेनेन नमुचेः शिर इन्द्रो दवर्तयः वृषवाजदजयस्पृधः सोमो राजा ऋतगुंसुत अरजीखेणा जहान्मृत्युम् ऋतेन सत्यमिन्द्रियं विपानग्गुं शुक्रमन्धस इन्द्रस्येन्द्रियमिदं पयो ऋतं मधु अतिभ्यः क्षीरं व्यपिबत् कृङ्गाङ्गिरसो धिया ऋतेन सत्यमिन्द्रियं विपानग्गुं शुक्रमन्धस इन्द्रस्येन्द्रियमिदं पयो ऋतं मधु। सोममध्योऽप्यपिबच्छन्दसाहगुंसः शुचिखत ऋतेन सत्यमिन्द्रियं विपानग्गुं शुक्रमन्धस इन्द्रस्येन्द्रियमिदं पयो ऋतं मधु अन्नात् परिसृतो रसं ब्रह्मणाव्यपिबत्क्षत्रं पयः सोमं प्रजापतिः ऋतेन सत्यमिन्द्रियं विपानग्गुं शुक्रमन्धस इन्द्रस्येन्द्रियमिदं पयो ऋतं मधु रेतो मूत्रं विजहाति योनिं प्रविशदिन्द्रियम् गर्भो जरायुणावृत उल्बञ्जहाति जन्मना ऋतेन सत्यमिन्द्रियं विपानग्गुं शुक्रमन्धस इन्द्रस्येन्द्रियमिदं पयो ऋतं मधु दृष्ट्वा रूपे व्याकरोत्सत्यानृते प्रजापतिः अश्रद्धामनृते दधाच्छ्रद्धाग्गुंसत्ये प्रजापतिः ऋतेन सत्यमिन्द्रियं विपानग्गुं शुक्रमन्धस इन्द्रस्येन्द्रियमिदं पयो ऋतं मधु वेदेन रूपे व्यपिबत्सुता सुतौ प्रजापतिः ऋतेन सत्यमिन्द्रियं विपानग्गुं शुक्रमन्धस इन्द्रस्येन्द्रियमिदं पयो ऋतं मधु दृष्ट्वा परिसृतो रसग्गुं शुक्रेण शुक्रं व्यपिबत् पयः सोमं प्रजापतिः ऋतेन सत्यमिन्द्रियं विपानग्गुं शुक्रमन्धस इन्द्रस्येन्द्रियमिदं पयो ऋतं मधु शीसेन तन्त्रं मनसा मनीखिण ऊर्णा सूत्रेण कवयो भयन्ति अश्विनाजन्यग्गुं सविता सरस्वतीन्द्रस्य रूपं वरुणोऽभिखर्यन्न तदस्य रूपममृतग्गुं शचीभिस्तिसरो दधुर्देवताः सग्गुं रराणाः लोमानि शखपैर्बाहुधा नातोक्कमाभिस्तवागस्यामाग्गुं समभवन्नलाजाः तादृशवीणाभिखजा रुद्रावर्तानि सरस्वती वयति पेशो अन्तरम् अस्थिमज्जानं मासरैः कारोतरेण दधतो गवान्त्वचि
सरस्वती मनसा पेशलम् वसुना सत्याभ्याम् भयति दर्शतम् वपुः रसम् परसृता नरोहितन्नग्नाहुर्धिरस्तसरन्नव्येम पयसा शुक्रममृतम् जनित्रग्ं सूरया मूत्राज्जनयन्तरेतः अपामतिम् दुर्मतिम् बाधमाना ऊवधियम् वातग्ं सभवन्तदारात इन्द्रः सुत्रामा हृदयेन सत्यम् पुरोडाशेन सविता जजान जकृत्क्लोमानम् वरुणोऽभिखज्यन्मतसने वायव्यैर्नमिनाति पित्तम् आन्त्राणि स्थालीर्मधुपिन्वमाना गुदाः पात्राणि सुदुघानधेनुः श्येन स्यपत्रन्न प्लीहा शचीभिरासन्दीनाभिरुदरन्न माता कुम्भोपनिष्ठुर्जनिता शचीभिर्जस्मिन्नग्रे जोन्याम् गर्भो अन्तः प्लाशिर्व्यक्तः शतधार उत्सो दुहेन कुम्भिस्वधाम् पितृभ्यः मुखगुं सदस्य शिर इत्सतेन जिह्वा पवित्रमश्विना संसरस्वती चप्पन्नपायुर्भिखगस्य बालो बस्तिर्न शेपो हरसातर्षवी अश्विभ्याम् चक्षुरमृतङ्ग्रहाभ्याम् छागेन तेजो हविखाश्रितेन पक्ष्माणि गोधूमैः कुवलैरुतानि पेशो न शुक्रमसितम् वसाते अविर्नमेखो न सिद्धिर्जाय प्राणस्य पन्था अमृतोग्रहाभ्याम् सरस्वत्युपवाकैर्व्यानन्नस्यानि वरेर्बदरैर्जजान इन्द्रस्य रूपमृखभो बलाय कर्णाभ्याग्श्रोत्रममृतङ्ग्रहाभ्याम् जवानबर्हिर्भ्रुविकेसराणि कर्कन्धुजग्ने मधुसारघम् मुखात् आत्मन्नुपस्थेन प्रेकस्य लोममुखे श्मश्रूणि न व्याघ्रलोम केशान शीरेखन्यशसे श्रियै शिखासिग्गु हस्य लोमत्विखिरिन्द्रियाणि अङ्गान्यात्मन्विखजातदश्विनात्मानमङ्गैः समधात् सरस्वती इन्द्रस्य रूपगुं शतमानमायुष्यन्द्रे न ज्योतिरमृतम् दधानाः सरस्वती जोन्याम् गर्भमन्तर्षविभ्याम् पत्नी सुकृतम् बिभर्ति अपाग्मुरसेन वरुणो न साम्नेन्द्रगुशर्यै जनयन्नप्सुराजा तेजः पशूनाग्मुहवीरिन्द्रियावत् परिसृता पयसा सारघम् मधु अश्विभ्याम् दुग्धम् भिखजा सरस्वत्या सुता सुताभ्याममृतः सोम इन्दुः ॐ